दैवतन्नः भगवान् वेङ्कटदेवदैवतन्नः श्री श्रीनिवासः परदैवतन्नः श्री श्रीनिवासः परमं धनं नः श्री श्रीनिवासः कुलदैवतन्नः श्री श्रीनिवासः परमागतिर्नः वक्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसे भूमकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः वयतु विजयता सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमायुष्यमारोग्यमावेदाक्षोभामानं महीयते धान्यं धनं बहुवक्त्रलाभं शतसंवत्सरं दीर्घायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलं भवति शतायुः पुरुषश्वरेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति धन्दुरितात्यग्निः ताग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले चतुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं मारयानुभ्योऽस्मान् हस्तिभिः दुर्गाणि विश्वा ऊष्य पृथिवी बहुलानमुर्वी भद्रः जातवेदस्सिन्धन्ननापादुरितादिपर्षि अग्ने त्रिलं मनसा तृणानोऽस्माकं भोद्यपितातनूनां पृथुराजितकं दहमानमुग्रमग्निकं हुवेम परमात्यधस्तादु दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताग्निः प्रोषणेद्योद्धरेषु धनात्यहोतानं यस्य दुःसीषे प्रतिष्ठति संकल्पसिद्धिरस्तु।